जाएंगे। चलिए शुरू करते हैं। मूकं करोति वाचालं पंगुं लंघयते गिरिं यत्कृपातमहं वन्दे परमानंद माधवम्। अत्र मातृकल्पाः पुष्पा महाशयाः समुपस्थिताः सन्ति। तासां चरणकमलेषु मे अनन्ताः प्रणामाः। भगवतः विश्वनाथस्य कृपया वयं सर्वे काश्यां तिष्ठामः। इयं खलु शास्त्रभूमिः, अतः शास्त्राणां कृते अवश्यम् अस्माभिः सर्वैः किञ्चित् विधेयमिति कृत्वा अस्मिन् महामारी काले अयं कल्पः आनीतः। अयं सम्यगपि अस्ति यत्र कुत्रापि देशे ये केचनपि प्रतिभावन्तः तिष्ठन्ति ते सर्वेपि लाभं प्राप्नुवन्ति। अतः महदिदं कार्यम्। अस्माभिः इयं कार्यशाला स्वाध्याय कार्यशाला न केवलं पाठयितुम् आरब्धा अपितु पठनार्थमपि आरब्धा। भवतां समेषां कृते यत्किमपि अस्माभिः अधीतं तद् यथा कालं यथामति उच्यते। अनन्तरं भवतां कृते प्रतिदिनं 15 निमेषाः प्रदीयन्ते। प्रश्नाः अपि कर्तुं शक्यन्ते। प्रश्नानाम् उत्तराणि तस्मिन् दिने सम्भवति तस्मिन् दिने एव उत्तरं दास्यामः। न सम्भवति चेत् दृष्ट्वा पठित्वा वा अवश्यम् उत्तरं दास्यामः। इदानीम् अस्माभिः भूमिकां विहाय प्रौढमनोरमायाः यत् कारकप्रकरणं शब्दरत्न सहितं तत् प्रकरणम् अधिकृत्य व्याख्यानम् आरभ्यते। यद्यपि अत्र कौमुदी विषये बहुधा व्याख्यानं संदर्भः प्रसंगश्च उच्यते, अतः सर्वं विहाय साक्षात् अहं कारकप्रकरणे आगच्छामि। तस्य कारकप्रकरणस्य किमौचित्यं किमर्थमिदम् आरब्धम् एतत् सर्वम् उक्त्वा साक्षात् सूत्रव्याख्यानं कुर्मः। तत्र भवतां समेषां विदितचरमिदम् अस्य प्रकरणस्य नाम क्वचित् कारकप्रकरणं क्वचित् विभक्त्यर्थप्रकरणम्। सिद्धान्तकौमुद्याः यानि संस्करणानि उपलभ्यन्ते तेषु संस्करणेषु सर्वत्र प्रायेण कारकप्रकरणम् इत्येव नाम प्राप्यते। किन्तु तच्छिष्येण वरदराजाचार्येण या लघुसिद्धान्तकौमुदी विरचिता तस्यां लघुसिद्धान्तकौमुद्याम् इदं प्रकरणं विभक्त्यर्थप्रकरणम् इति उक्तम्। अतः अस्य प्रकरणस्य क्वचित् नाम क्वचित् च विभक्त्यर्थप्रकरणं नाम अस्माभिः अवलोक्यते, संज्ञा अवलोक्यते। अनयोर् मध्ये कस्य औचित्यम् इति विचारयामश्चेत् उभयत्रापि किञ्चित् कल्पनीयं भवति। कारकप्रकरणापेक्षया विभक्त्यर्थप्रकरणम् इति कथनं अधिकं सम्यगस्ति। कुतः इति चेत् अस्मिन् प्रकरणे केवलं कारकाणामेव निरूपणं नास्ति। यथा कर्मादीनि कारकाणि उक्त्वा कर्मादिषु कारकेषु इत्यादयः विभक्तयः विहिताः, तथैव सम्बन्धे अर्थेपि विभक्तिस्तावत् तत्र विहिता वर्तते। सम्बन्धस्य कारकत्वं नास्ति इति भवद्भिः ज्ञायते एव। अतः कथं कारकप्रकरणम् इति तदा उच्यते बाहुल्याभिप्रायेण व्यपदेशाः प्रकल्प्यन्ते। अत्र बाहुल्येन कारकाणां निरूपणम् अतएव कारकप्रकरणम् इति उक्तम्। विभक्त्यर्थप्रकरणे उच्यमाने तथा दूषणं नास्ति। कुतः सम्बन्धोऽपि विभक्त्यर्थः कारकमपि विभक्त्यर्थः। अतएव अग्रिमेषु कालेषु सर्वैः अस्य नाम विभक्त्यर्थप्रकरणं दत्तम्। सम्बन्धस्यापि कारकत्वं व्यवहारिकं कारकत्वं परिभाषेन्दुशेखरे भूति टीकायां निरूपितम्। किन्तु तद् व्यवहारिकं कारकत्वं कुत्र निरूपितं? तत्र एका परिभाषा वर्तते तद्विभक्तेः कारक विभक्तिर्वलीयसी। तत्र सम्बन्धस्यापि कारकत्वं, किन्तु तत्कारकत्वं परिभाषा उपयोग मात्राय न तु सार्वत्रिकं तत्कारकत्वम्। अतः विभक्त्यर्थ प्रकरणं युक्तं नाम भाति। अत्र इदानीं विचार्यते अस्मिन् कारक प्रकरणे प्रातिपदिकार्थ लिंग परिमाण वचन मात्रे प्रथमा संबोधने च कर्मणि द्वितीया कर्तृकरणयोः तृतीया इत्यादीनि सूत्राणि दत्तानि सन्ति। आपाततः एतानि सूत्राणि पश्यामश्चेत् इदमस्माभिः ज्ञायते एभिः सूत्रैः प्रथमा विभक्तिः द्वितीया विभक्तिः तृतीया विभक्ति विधीयते।
अतः प्रथमादि विभक्ति विधानाय एतेषां सूत्राणां तत्र प्रादुर्भाव इति आपाततः प्रतीयते, किन्तु तथा नास्ति। यतोहि यदा अजन्त पुलिंग प्रकरणं वयं पठामः पाठयामः वा तत्र एकं सूत्रं सर्वैरपि ज्ञायते, सौजसमौट् षष्ठाभ्यां भिस् सूत्रं वर्तते। अनेन सूत्रेण प्रथमा द्वितीया संज्ञकाः तरवाः स्वादयः विभक्तयः विधीयन्ते। तत्र ज्ञाप्रातिपदिकात् इति अधिकारसूत्रं, प्रत्ययः परश्च अधिकारसूत्रम्, एतानि सर्वाणि सूत्राणि सौजसमौट् इति सूत्रे आयान्ति। एवञ्च यन्तात् आवन्तात् प्रातिपदिकाच्च परे स्वादयः प्रत्ययाः विधीयन्ते, अथवा यन्तात् आवन्तात् प्रातिपदिकाच्च परे स्वादयः भवन्ति, ते च प्रत्यय संज्ञकाः। एवं रूपेण अस्य सूत्रस्य अर्थः जायते। एवञ्च किम् आयातं, गयन्तम् उद्दिश्य आवन्तम् उद्दिश्य प्रातिपदिकञ्च उद्दिश्य सर्वाः स्वादि विभक्तयः सर्वे स्वादि प्रत्ययाः अनेनैव सूत्रेण विहिताः भवन्ति। तर्हि प्रातिपदिकार्थ लिंग परिमाण वचन मात्रे प्रथमा कर्मणि द्वितीया इत्यादीनां सूत्राणां का आवश्यकता। यतोहि तत्रैव छात्रा अस्माभिः पाठ्यन्ते रामः, रामौ, रामाः, रामं, रामौ, रामान्, रामेण, रामाभ्याम् इत्यादीनि सर्वाणि अपि रूपाणि तेनैव सूत्रेण सिद्ध्यन्ति। अर्थात् प्रथमा भवेत्, द्वितीया वा भवेत्, तृतीया वा भवेत्, इमाः सर्वाः विभक्तयः तेनैव सूत्रेण जायन्ते चेत् पुनः तेषां प्रथमादि संज्ञकानां प्रत्ययानां विधानाय इमानि सूत्राणि व्यर्थानि भवन्ति। किमर्थम् एतेषां सूत्राणाम् आरम्भः इति शंका भवति। तदुत्तरे प्रायेण भवद्भिः सर्वैः ज्ञायते, नागोजी भट्टेन लघु शब्देन्दुशेखरे एका पंक्ति लिखिता, सौजसमौट् इति सूत्र विहितानां स्वादि प्रत्ययानां अर्थ विशेष व्यवस्थां दर्शयितुम् आह प्रातिपदिकार्थ लिंग परिमाण वचन मात्रे प्रथमाय। अर्थात ये भी प्रातिपदिकार्थ लिंग परिमाण वचन मात्रे प्रथमा इत्यादि भी सूत्रैः प्रथमादयः विभक्तयः नैव विधीयन्ते, अपि ज्ञन्तात् आवन्तात् प्रातिपदिकाच्च परे सौजसमौट् इति सूत्रेण विहितानां स्वादि प्रत्ययानां अर्थ विशेष व्यवस्था संपाद्यते। तर्हि जिज्ञासा भवति, भो अर्थ विशेष व्यवस्था न क्रियते चेत् किं दूषणम्? शब्दाः तु सिद्ध्यन्ति एव, रूपाणि तु सिद्ध्यन्ति एव, अर्थ विशेष व्यवस्था मास्तु। तदा उच्यते, प्रायेण सर्वत्र टीकायां निरूपणं कृतं वर्तते, भवद्भिः दृष्टमपि स्यात्, तथापि अध्यापनं यथाक्रमं करणीयमिति कृत्वा सर्वमिदानीम् उच्यते। तत्र एवमस्ति, परिभाषेन्दुशेखरस्य तन्त्रशेष प्रकरणे एका परिभाषा आयाति, सा च परिभाषा अनिर्दिष्टार्थाः प्रत्ययाः एवञ्च अनिर्दिष्टार्थाः प्रत्ययाः स्वार्थे भवन्ति इति परिभाषया येषां प्रत्ययानां कश्चन अर्थविशेषः नैव निर्दिष्टः ते प्रत्ययाः स्वार्थे भवन्ति। अनिर्दिष्टार्थाः इत्यत्र न निर्दिष्टः अनिर्दिष्टः, अनिर्दिष्टः अर्थः येषान्ते अनिर्दिष्टार्थाः प्रत्ययाः, येषां प्रत्ययानां कश्चन अर्थविशेषो न निर्दिष्टः ते प्रत्ययाः स्वार्थे भवन्ति। येषां तु अर्थ निर्दिष्टः तेषां स्वार्थः भवति। पश्यतु भो, अत्र परिभाषायां स्वार्थ शब्देन स्वीयार्थः ग्राह्यः।
अर्थात येषां प्रत्ययानां कश्चन अर्थः न निर्दिष्टः तेषां स्वस्य अर्थः न भवति, अपितु स्वसंबंधी प्रकृति अर्थः एव तेषां प्रत्ययानाम् अर्थः। यथा याव एव यावकः, अत्र स्वार्थिकस्य क प्रत्ययस्य स्वस्य कश्चन प्रकृत्यर्थात् भिन्नः अर्थः नास्ति, अपितु याव इति प्रकृत्या यस्तावत् अर्थः प्रतिपाद्यते तमेव अर्थम् अनुवदति क प्रत्ययः। क प्रत्ययस्य कश्चन अतिरिक्तो अर्थः नास्ति, किन्तु येषां प्रत्ययानां कश्चन अर्थः निर्दिष्टः ते प्रत्यया तु स्वस्य अर्थे भवन्ति, अर्थात् प्रकृत्यर्थात् भिन्नः तेषाम् अर्थः भवति। यथा वाचकः इत्यत्र पच धातुः प्रकृतिः अक इति प्रत्ययः, तत्र अक प्रत्ययस्य कर्तरि कृत इति सूत्रेण कर्ता अर्थः निर्दिष्टः, अतः सः स्वार्थिकः प्रत्ययः नास्ति, अपितु प्रकृत्यर्थात् भिन्नः कर्तृरूपः अर्थः प्रत्ययेन प्रतीयते। किन्तु येषां प्रत्ययानां कश्चन अर्थ विशेषः नैव निर्दिष्टः ते प्रत्ययाः स्वार्थे अर्थात् प्रकृत्यर्थे भवन्ति। तर्हि प्रकृतेपि प्रातिपदिकार्थ लिंग परिमाण वचन मात्रे प्रथमा इत्यादीनि सूत्राणि नोच्यन्ते, केवलं ज्ञन्तात् आवन्तात् प्रातिपदिकाच्च परे स्वादयः प्रत्ययाः विधीयन्ते, तदा किं भवति? एवं करणे तत्र स्वादि प्रत्ययानां स्वार्थिकत्वं स्यात्। अत्र किंचित भवतावधेयम्। वस्तुतः ज्ञाप प्रातिपदिकात् इति सूत्रे ज्ञाप ग्रहणम् अस्पष्टार्थम्, प्रातिपदिकात् स्वादयः विधीयन्ते। यदि एतेषाम् अर्थ निर्देशः न स्यात् तर्हि एते प्रत्ययाः स्वार्थिका स्युः, अर्थात् प्रकृत्यर्थे स्युः। प्रकृति पदम पदम प्रतीति विग्रह वाक्यम वक्तव्यम, न तु पदम पदम इति विग्रह वाक्यम। अत्रापि न भ्रमितव्यम। केचन वदन्ति शेखर कार्येणापि अयं विषयः आनीतः, उक्तार्थानाम् अप्रयोगः इति न्यायः वाचक विषये प्रवर्तते, द्योतक विषये न प्रवर्तते इति कैश्चित् प्रतिपादितम्। प्रकृते तु द्विर्वचनं द्योतकं प्रति शब्दः अपि द्योतकः, उभयो द्योतकत्वात् द्योतक विषये उक्तार्थानाम् अप्रयोगः इति न्यायः न प्रवर्तते। अतः अत्र उभयोः प्रयोगः भवितुम् अर्हति इति केचित् वदन्ति, तदपि न युक्तम्। उक्तार्थानाम् अप्रयोगः इति न्यायः यथा वाचक विषये प्रवर्तते तथा द्योतक विषयेपि प्रवर्तते। अयं विषयः अनभीते इति सूत्र व्याख्यानावसरे स्वयमेव नागेशेन प्रतिपादितः, यत् उक्तार्थानाम् अप्रयोगः इति न्यायः यथा वाचक विषये तथा द्योतक विषये। अतः अत्र शंका तु भवत्येव, द्विर्वचनेन विप्सा यदि द्योत्यायां विप्सायां पुनः प्रतिशब्दस्य प्रयोगः कथं? तदा एकमेव उत्तरं, भाष्यमेव सरलम्। भाष्यकृता द्विर्वचनेन विप्सायाः उक्तत्वेपि पुनः प्रतिशब्दस्य प्रयोगः कृतः इति कृत्वा अत्र प्रतिशब्दः प्रयुज्यते। द्विर्वचनम् अपि वर्तते, सहैव उभयोः प्रयोगः लौकिके विग्रहे वाक्ये, किन्तु अलौकिके द्विर्वचनं न भवति। कुतः? सुपा सुपः इत्यत्र एकत्वस्य विवक्षितत्वात्। तत्र प्रमाणं यद्यपि शास्त्रे सूत्रे लिंगवचनम् अतन्त्रं, किन्तु विशेष यत्नेन अत्र ज्ञाप्यते। एकं वार्तिकं कालाः परिमाणिना इति सूत्रे तत्र भट्टोजि दीक्षितेन उद्धृतं। किं तद् वार्तिकम् अस्ति भो? उत्तरपदे परिमाणिना द्विगोः सिद्धये बहूनां तत्पुरुषस्य वदतु अत्र। उत्तरपदे परिमाणिना द्विगोः उत्तरपदे परिमाणिना द्विगोः सिद्धये बहूनां तत्पुरुषस्य उपसंख्यानं कर्तव्यम्। यदि बहूनां सुबन्तानां तत्पुरुषः सुतरां स्यात् तर्हि अस्य वचनस्य आवश्यकता एव न स्यात्।
अतः इदमेव वार्तिक वचनं ज्ञापयति सुपा सुप इत्यत्र एकत्वं विवक्षितम्। अतएव अलौकिके विग्रह वाक्ये पद अम प्रति इत्येव विग्रह प्रदर्शनीयः। एवञ्च इदानीं किं जातं, प्रतिपदम् इत्यत्र अव्ययीभावः, किन्तु अर्थः कः? छात्रैः सर्वैः उच्यते पदं पदं प्रति इति प्रतिपदम्, अत्र अव्ययीभावः, किन्तु अर्थः कः? सामान्य भाषायां प्रतिपदं प्रतिवृक्षं प्रतिजनं प्रतिमानवम् इत्यस्य को अर्थः? यथा मया पूर्वं प्रतिपादितम्, अत्र व्याप्तिः नाम साकल्येन संबंधः, अर्थात प्रतिमानवं भोजय। प्रतिमानवं भोजय इत्यस्य का अर्थ? सर्वान् मानवान् भोजय इत्यर्थः। अतः सर्विति अर्थ प्रतिपादनाय अयं समासः जायते। अतः प्रतिपदम् इत्यस्य सकलं पदं सर्वाणि पदानि इति अर्थः जायते। इदानीं प्रतिपदम् इति जातम्। अत्र बहवः विषयाः एकस्मिन् प्रबन्धे मया लिखिताः। सब प्रबन्धः भवद्भिः राष्ट्रीय परिशीलनम् इति पत्रिका एका वर्तते, तस्मिन् प्रबन्धे समास विषये बहुधा लिखितं। सब प्रबन्धः कदाचित् भवता द्रष्टव्यः। इदानीं प्रतिपदम् अर्हति इत्यर्थे प्रातिपदिकम् इति रूपं भवति। प्रतिपदम् अर्हति, एकं सूत्रम् अर्हति अस्ति, तदर्हति इति। अस्य सूत्रस्य अयम् अर्थः, द्वितीयान्तात् सुबन्तात् अर्हति अर्थे ठयादयः प्रत्ययाः भवन्ति। अतः प्रतिपदम् अर्हति, प्रतिपदम् इति द्वितीयान्तम्, अतः द्वितीयान्तात् समर्थ सुबन्तात् अर्हति अर्थे तत्र ठय प्रत्यय। एवञ्च प्रतिपद अम ठय रूपाणि भवद्भिः ज्ञायन्ते। तत्र ठ इत्यस्य इकादेशः अनन्तरं सुब्लुक् अनन्तरम् आदिवृद्धिः प्रातिपदिकम् इति रूपं भवति। अतः पदं प्रतिपदम् अर्हति इति लौकिक विग्रहवाक्यम् इत्यर्थे प्रतिपद अम इति द्वितीयान्तात् सुबन्तात् अर्हति अर्थे ठय प्रत्ययः एवञ्च प्रातिपदिकम् इति रूपं सिद्ध्यति। अत्र विवेचनम् अद्य करणीयमस्ति। सर्वादौ अयं सामान्य विषयः एकेन पंडितेन एकदा मां प्रति उक्तं, भो प्रातिपदिकम् इति उच्यते, प्रातिपदिकम् इति कथनं तु लिंगानुशासन विरुद्धम्। तत्र लिंगानुशासने एकं वचनं भगवता पाणिनिना पठितं कोपधः। कोपधः इति सूत्रस्य अर्थः भवति, कोपधः अदन्तः शब्दः पुलिंगे भवति, पुलिंगाधिकारे इदं वचनम्। अतः प्रातिपदिक शब्दः कोपधः अस्ति अथ च अदन्तः अस्ति। प्रातिपदिक शब्दे कोपधत्वमपि अस्ति अदन्तत्वमपि अस्ति। अतः कोपधत्वात् अदन्तत्वाच्च अत्र पुंस्त्वेन भाव्यं कथं नपुंसकत्वमिति, अर्थात प्रातिपदिकः इति भवेत्, प्रातिपदिकम् इति नपुंसकं कथम् उच्यते। तदा मया उक्तं, भो अर्थवद धातुर प्रत्ययः प्रातिपदिकम्, अत्र प्रातिपदिकम् इति नपुंसकम्, अतः निर्देशात् नपुंसकम् इति उच्यते। किन्तु तेन उक्तं निर्देशः तु अस्त्येव, किन्तु तत्र लिंगानुशासनमपि किञ्चित् प्रमाणं भवेत्, तद् वदतु। तदा स्मरणम् अस्माकं नासीत्। ते इदानीमपि पण्डिताः सन्ति प्रतापगढ़ नगरे, ते रामप्रसाद त्रिपाठी चरणा आसन्, तेषां शिष्याः, तेषां मित्राणि इव आसन्, तेषां गृहे ते प्राप्ताः। तदा तैरेव उक्तं लिंगानुशासने एकं सूत्रमस्ति, चीबुक सालुक प्रातिपदिकांशकोन्मुखानि नपुंसके, अर्थात कोपधः इति सूत्रस्य अपवादभूतं सूत्रम्। अस्मिन् सूत्रे अनेकानि प्रातिपदिकानि पठितानि, यानि कोपधत्वेपि नपुंसकलिंगानि भवन्ति। यथा चीबुक सालुक प्रातिपदिक अंशुक उल्मुख इमानि प्रातिपदिकानि तत्र नपुंसके भवन्ति इति स्वयमेव भगवता पाणिनिना तत्र प्रोक्तम्। अतः प्रातिपदिकः इति न भवति, प्रातिपदिकम् इति नपुंसकमेव भवति। इदं सूत्रं भवद्भिरपि सदा स्मर्तव्यम्। पूर्वं सूत्रमस्ति कोपधः, अनेन पुंस्त्वं विधीयते,
एतस्य उदाहरणं तु अस्तवकः कलकः इति। पुनः तदपवादभूतं सूत्रं तत्रैव पठितं चीबुक सालुक प्रातिपदिकांशकोल्मुकानि नपुंसके। अतः अनेन सूत्रेण प्रातिपदिकस्य नपुंसकत्वमस्ति इति कृत्वा प्रतिपदम् अर्हति इति प्रातिपदिकं नपुंसकत्वेन व्यवहारः अस्माभिः क्रियते, तथैव सर्वत्र दृश्यते। अथ च निर्देशः अपि मानं, बहुधा प्रयोगः अपि प्रमाणम्। अतः यद्यपि लिंगम शिष्यम लोकाश्रयत्वात् इति भगवता भाष्यकृता प्रोक्तम्, किंतु सर्वत्र लिंगानुशासनस्य तिरस्कारः एव करणीयः इति न। यदि किंचित गमकं नास्ति तत्र कोशः अपि प्रमाणं भवति, लिंगानुशासनमपि प्रमाणं भवति। अयं विषयः सभापति शर्मोपाध्यायेन महता समारंभेण प्रतिपादितः वर्तते। स्त्री प्रत्यय प्रकरणस्य आदौ एकं पत्रं तेषां निबद्धं वर्तते, शोधपत्रं। तत् शोधपत्रं भवता अवश्यं पठनीयम्। अतः लिंगानुशासनस्य सर्वथा औचित्यं नास्ति कि न। यत्र किमपि गमकं नास्ति अथवा यत्र विरोधः नास्ति तत्र लिंगानुशासनस्यापि प्रामाण्यम् अस्माभिः वक्तव्यमेव। अनन्तरम् इदानीम् एकः विषयः सावधानेन चेतसा सावधानेन मनसा भवद्भिः इदानीं श्रोतव्यम्। किमस्ति? प्रतिपदम् अर्हति इत्यर्थे प्रातिपदिक शब्दस्य निष्पत्तिः साधनम् अस्माभिः अन्यैश्च प्रदर्श्यते, किंतु प्रातिपदिक शब्दस्य व्युत्पत्ति कथं प्रदर्श्यते? यथा वृद्धिरादैच इति सूत्रम् संज्ञा सूत्रं वर्तते, शक्ति ग्राहकम् इदं सूत्रम्। इदं सूत्रम् अस्मान् बोधयति आदैच रूपे अर्थे वृद्धि पदम सक्तम, अर्थात वृद्धि पदस्य शक्तिः आ औ ऐ इति त्रिषु वर्णेषु वर्तते। अर्थात अस्मिन् व्याकरण शास्त्रे अस्याम् अष्टाध्याय्यां क्वचित् वृद्धि पदम आगच्छति, तदा वृद्धि पदेन आदैचः बोधव्याः इति पाणिनि वदति। अतः वृद्धि पदस्य का व्युत्पत्तिः, का धातु, का प्रत्यय इति चिंता अस्माभिः न क्रियते। यतो हि वृद्धि शब्दः रूढः समुदाय शक्त्या व्याकरण शास्त्रे आदैच रूपम अर्थम बोधयति। एवमेव टी संज्ञा, घु संज्ञा, भ संज्ञा तत्र व्युत्पत्तिः अस्माभिः न क्रियते, न भवता श्रूयते। साक्षादेव टी पदेन तत्र महद् इत्यत्र अत् इत्यस्य बोधः, तत्र भ इति पदेन प्रकृतेर बोधः, अजादिषु प्रत्ययेषु परतः, तत्र व्युत्पत्तिः न भवति। तथैव अर्थवद धातुर प्रत्ययः प्रातिपदिकं कृतद्धित समासाश्च इति सूत्रद्वयं प्रातिपदिक संज्ञा विधायकं वरिवृत्यते अष्टाध्याय्यां। तत्र प्रातिपदिक पदेन कस्य ग्रहणम् इत्यत्र अस्माभिः चिंता एव न करणीया। यतो हि धातु भिन्नं, प्रत्यय भिन्नं, प्रत्यांत तदादि भिन्नं, अर्थवत् शब्द स्वरूपम, प्रातिपदिक पद शक्यम, प्रातिपदिक पद ग्राह्यम इति स्वयमेव भगवान पाणिनिः बोधयति। तथैव कृदंत तदादि, तद्धितांत तदादि समासश्च इमे त्रयः शब्दाः प्रातिपदिक शक्याः प्रातिपदिक शब्देन ग्राह्या इति द्वितीयं सूत्रं बोधयति। अतः आहत्य किं जातम्? धातु भिन्न, प्रत्यय भिन्न, प्रत्यांत तदादि भिन्ने अर्थवत् शब्द स्वरूपे कृदन्ते तद्धितान्ते समासे प्रातिपदिक पदस्य शक्तिः आभ्याम सूत्राभ्याम बोध्यते। आभ्याम सूत्राभ्याम एषु अर्थेषु प्रातिपदिक पदस्य शक्तिः अस्माभिः गृहीता एव। अतः प्रातिपदिक इति कथनेन घटादयः शब्दाः अर्थवन्तः औबुध्यन्ते, क्लेशः न भवति। तर्हि कथम् इदानीम् अत्र सूत्रे प्रातिपदिक शब्दस्य व्युत्पत्तिः क्रियते? तदा उच्यते यथा कर्म प्रवचनीय इत्यादयः संज्ञाः योगरूढाः
न केवलम रूढ़ा तदवत प्रातिपदिक संज्ञापि न केवलम रूढ़ा संज्ञा अपितु अन्वर्थ संज्ञा। अतः अन्वर्थ संज्ञात्वं प्रतिपादयितुम् इदानीं व्युत्पत्तिः अस्माभिः आश्रियते। अर्थात रूढ़्यासक्त्या ये अर्था अवबोध्यन्ते प्रातिपदिक शब्देन तएव अर्थाः योगशक्त्या। पढ़ा रहा कुछ म्यूट करिए, कौन बोल रहा है भाई? म्यूट करिए। चलिए बोलिए। तएव अर्थः प्रातिपदिक शब्दस्य व्युत्पत्त्यापि अवगम्यते इति बोधनाय अयं प्रयासः कश्चन कृतः। अर्थात प्रातिपदिक शब्दः योगरूढः, योगरूढत्वम् अस्य यथा पंकज शब्दस्य योगरूढत्वं तथैव प्रातिपदिक शब्दस्यापि योगरूढत्वम् इति वक्तुम् इदानीं व्युत्पत्तिः प्रदर्श्यते। किन्तु अस्माकम् इयं चिन्ता यथा प्रातिपदिक इति समुदायशक्त्या रूढ्या यः अर्थः प्रतीयते तस्यैव अर्थस्य प्रतीतिः व्युत्पत्त्या अवयवशक्त्या भवितुम् अर्हति न वा? तदर्थम् इदानीं चिन्ता प्रवर्तते। भवन्तः पश्यन्तु एकवारं। प्रतिपदम् अर्हति इत्यर्थे ठय प्रत्ययः, पूर्वं तु ठय प्रत्ययस्य चिन्ता। तदर्हति इति सूत्रेण द्वितीयान्तात् सुबन्तात् अर्हत्यर्थे ठय प्रत्ययः विधीयते। किन्तु अर्ह धातुः योग्य भवनार्थकः, अर्हति इत्यस्य योग्यो भवति इत्यर्थः। तर्हि योग्य भवनार्थकः अर्ह धातुः अकर्मकः, तस्य अकर्मकत्वात् तद्योगे द्वितीयान्तं सुबन्तमेव न लभ्यते, कथं ठय प्रत्ययः? अतएव तत्र सिद्धांत कौमुद्यां वृत्तिं पश्यन्तु। तत्र किमुक्तं? लब्धुम् इति पदस्य अध्यारः तत्र कृतः। अर्थात लब्धुम् योग्यं भवति, अर्हत इत्यस्य अर्थः कृतः। तर्हि लभ धातुः सकर्मकः, अतः इदानीं तस्य सकर्मकत्वात् कर्म प्राप्यते, कर्मणि द्वितीया, अतः द्वितीयान्तं सुबन्तं लभ्यते। अतः प्रकृतेपि प्रतिपदं लब्धुम् अर्हति योग्यं भवति यत् तत् प्रातिपदिकम्। अर्थात हिंदी भाषा में बदामश्चेत प्रत्येक पद को जो प्राप्त कर सकता है वो प्रातिपदिक है। यथा पंके जायते इति पंकजम, अर्थात पंकाधिकरणक जनीकर्ता यस्य उत्पत्ति ही पंके जाता सब पदार्थः पंकज पदार्थः पंकज शब्द व्युत्पत्त्या अवगम्यते। तथैव अत्र प्रतिपदम, प्रतिपदं नाम संपूर्णं पदम सकलानि पदानि लब्धुं प्राप्तुं अर्हति यत् तत् प्रातिपदिकम्। इदानीं पश्यतु, प्रातिपदिकं तदस्ति यत् सर्वाणि पदानि लभते, अर्थात सर्वाणि पदानि यत् प्राप्नोति तत् प्रातिपदिकम्। तत्र जिज्ञासा भवति। यथा एकम् उदाहरणम् अहं वदामि। प्रातिपदिकम् अस्ति राम इति, विभक्तिं विहाय विभक्तिरहितं शब्दस्वरूपं रामेति प्रातिपदिकम्। रामेति प्रातिपदिकं पदम लब्धुम् अर्हति, अर्थात पदम प्राप्नोति, अतएव प्रातिपदिकम् उच्यते। तदा जिज्ञासा भवति केन रूपेण लब्धुम् अर्हति? तदा लक्ष्मी टीका कृता एवं प्रतिपादनं कृतं भवता तत्र द्रष्टव्यमपि। लब्धूनाम् उद्देश्यतया लब्धुम् अर्हति, एकं पदम् अन्यदपि योजितम्। एवं इदानीं किं जातं? प्रतिपदम् उद्देश्यतया उद्देश्य विधया लब्धुम् प्राप्तुम् अर्हति यत् तत् प्रातिपदिकम्। तर्हि पुनरपि चिंता, अस्य को अभिप्रायः? अर्थात प्रातिपदिकं तद् भवति यस्य उद्देश्यं पदं भवति। तर्हि इदं तु न भवति भो।
प्रातिपदिकस्य उद्देश्यं पदम न भवति अपितु पूर्वं प्रातिपदिक संज्ञायाः परम विभक्ति उत्पत्तिः विभक्त्यन्तस्य पद संज्ञा तु पश्चात् भवति पदम प्रातिपदिकस्य उद्देश्यं न भवति अतः इयं व्युत्पत्तिः प्रातिपदिके सामान्यतः न संघटते इति शंकां विधाय समाधानमपि तेनैव दत्तम् तत्र उक्तं प्रतिपद घटकं पद पदम नैव सुबंत तिगंत परम यदि पद शब्दस्य सुबंतम तिगंतम इति अर्थः क्रियते तदा अर्थः भवति सर्वाणि पदानि अर्थात सर्वाणि सुबंतानि तिगंतानि यद उद्देश्यतया लब्धुमर्हति तत्प्रातिपदिकम् तदा व्युत्पत्तेः संघटनं न भवति यतो हि प्रातिपदिकस्य उद्देश्यं सुबंतं तिगंतं वा न भवति अतः तत्र उक्तम् अत्रत्यं प्रतिपद घटकं पद पदम पारिभाषिकं ग्राह्यम् अर्थात पद पदम किं परमिति चेत् तत्र उक्तं वर्तते प्रातिपदिक संज्ञानिष्ठ विधेयता निरूपित उद्देश्यतावच्छेदक धर्मवत परम अर्थात अत्र पद शब्दस्य अर्थः सुबंतं तिगंतं नास्ति अपितु प्रातिपदिक संज्ञानिष्ठ विधेयता निरूपित उद्देश्यतावच्छेदक धर्मवत परम पद पदम अस्य समन्वयः श्रोतॄणां कृते एकं निवेदनम् भवद्भिः धैर्यं स्थापनीयम् ये अधिकम् इच्छन्ति ते अधिकं गृह्णन्तु सर्वम् उच्यते कौमुदी अपि मध्ये मध्ये उच्यते प्रौढ मनोरमा अपि उच्यते अतः धैर्यं किञ्चित् प्रतिपादनीयम् अतः इदानीं किं भवति प्रातिपदिक संज्ञानिष्ठ विधेयता निरूपित उद्देश्यतावच्छेदक धर्मवत् परम पद पदम तर्हि प्रकृते पश्यतु प्रातिपदिक संज्ञा विधायकं सूत्रद्वयं किं किं सूत्रम् अर्थवद धातुर प्रत्ययः प्रातिपदिकं कृतद्धित समासाश्च आभ्याम सूत्राभ्याम प्रातिपदिक संज्ञा विधीयते अतः एतस्य सूत्रयुगलस्य विधेयं प्रातिपदिकम् अर्थात प्रातिपदिक संज्ञा विधेया अतः विधेयता प्रातिपदिक संज्ञायां तिष्ठति सूत्रद्वयस्य उद्देश्यं किं पूर्व सूत्रस्य उद्देश्यं धातु भिन्नं प्रत्यय भिन्नं प्रत्यांतदादि भिन्नं अर्थवत् शब्द स्वरूपम उद्देश्यं द्वितीयस्य सूत्रस्य उद्देश्यं कृदंत शब्द स्वरूपम तद्धितांत शब्द स्वरूपम समास शब्द स्वरूपम समासस्य अर्थात चत्वारि अत्र उद्देश्यानि सन्ति विधेयञ्च एकं प्रातिपदिकम् अतः चतुर्षु उद्देश्यता तिष्ठति विधेयता प्रातिपदिक संज्ञायाम् उद्देश्यता विधेयता निरूपिता भवति विधेयता च उद्देश्यता निरूपिता भवति प्रकृते प्रातिपदिक संज्ञा या वर्तते तन्निष्ठा या विधेयता तादृश विधेयता निरूपिता उद्देश्यता चतुर्षु वर्तते कुत्र कुत्र धातु भिन्न प्रत्यय भिन्न प्रत्यांतदादि भिन्नार्थवत् शब्द स्वरूपे पुनः कृदन्ते कृदन्त तदादौ तद्धितान्त तदादौ समासे च उद्देश्यतावच्छेदकाः चत्वारः धर्माः भवन्ति के धर्माः तत्र धातु भिन्न प्रत्यांतदादि भिन्नार्थवत्वं पुनः कृदन्त तदादित्वं तद्धितान्त तदादित्वं समासत्वं च एते चत्वारः धर्माः उद्देश्यतावच्छेदकाः सन्ति अर्थात प्रातिपदिक संज्ञानिष्ठ विधेयता निरूपित उद्देश्यतावच्छेदकाः ये चत्वारः धर्माः तादृश धर्मवन्तः ये सन्ति त एव अत्र पद शब्देन ग्राह्याः अर्थात तादृश धर्मवन्तः के तदा एवं आयाति धातु भिन्न प्रत्यय भिन्न प्रत्यांतदादि भिन्नम अर्थवत् शब्द स्वरूपम कृदंत तदादि तदितांत तदादि समासस्य इमे तादृश धर्मवन्तः भवन्ति
अतः इमेव शब्दाः प्रतिपद शब्द घटकेन पद शब्देन ग्राह्याः सन्ति। एवंच प्रतिपदम इत्यस्य अर्थः भवति प्रतिपदम सर्वं पदम सकलं पदम सकलानि पदानि कानि च तानि पदानि नैव सुबन्तानि नैव तिगन्तानि अपितु तानि धातु भिन्न प्रत्यय भिन्न प्रत्यांतदादि भिन्न शब्द स्वरूपम अर्थवत् शब्द स्वरूपम। एक बार हम पुनरपि वदामि। धातु भिन्नम प्रत्यय भिन्नम प्रत्यांतदादि भिन्नम अर्थवत् शब्द स्वरूपम कृदंत तदादि तदितांत तदादि समासः। इमे शब्दाः प्रतिपद घटक पद शब्देन ग्राह्याः एवंच प्रतिपदम उद्देश्यतया लब्धुम अर्हति इत्यस्य अर्थः भवति प्रतिपदम अर्थात सकलम पदम किम किम धातु भिन्नम प्रत्यय भिन्नम प्रत्यांतदादि भिन्नम अर्थवत् शब्द स्वरूपम एकम कृदंतम द्वितीयम तद्धितांतम तृतीयम समासम चतुर्थम एतत् चतुष्टयम उद्देश्यतया उद्देश्य विधया यल्लब्धुम अर्हति तत्प्रातिपदिकम्। इदानीम् इयं व्युत्पत्ति घटते कुत इति चेत् प्रातिपदिकस्य इमानि चत्वारि उद्देश्यानि भवन्ति। पूर्वसूत्रे धातु भिन्नं प्रत्यय भिन्नं प्रत्यांतदादि भिन्नं अर्थवत् शब्द स्वरूपम उद्देश्यम। द्वितीय सूत्रे त्रयम् उद्देश्यम किं किं कृदंत शब्द स्वरूपम तद्धितांत शब्द स्वरूपम समासस्य एवंच धातु भिन्नम प्रत्यय भिन्नम प्रत्यांतदादि भिन्नम अर्थवत् शब्द स्वरूपम कृदंतम तद्धितांतम समासंच यत् उद्देश्यतया लब्धुम अर्हति तदेव प्रातिपदिकं भवति। अर्थात प्रातिपदिकं तत् यस्य उद्देश्यं धातु भिन्नं प्रत्यय भिन्नं प्रत्यांतदादि भिन्नं अर्थवत् शब्द स्वरूपं भवति कृदंत शब्दः भवति तद्धितांत शब्दः भवति समासस्य भवति तदेव तत्त्वं प्रातिपदिक तत्त्वम्। अतः इयं व्युत्पत्तिः अत्र घटते। एवं प्रकारेण तत्र सभापति सर्वोपाध्यायेन अस्याः व्युत्पत्तेः संगतिः प्रतिपादिता वर्तते। एवंच पदम अर्हति इत्यर्थे तदर्हति इति सूत्रेण ठय प्रत्ययः भवति। अतः प्रातिपदिकम् इति शब्दस्य निष्पत्तिः कथञ्च अर्थसंगतिः इति मया प्रतिपादितम्। लेखः अपि ईमेल द्वारा भवतां कृते प्रेष्यते। यदि तत्र कश्चन सन्देहः वस्तुतः सभापति सर्वोपाध्यायेन यः पक्षः उपस्थापितः तं पक्षम् अनुद्य कश्चन मयापि विचारः कृतः किन्तु उच्यते चेत् तत्रैव महान् कालः गच्छति। अतः अग्रेपि वयं सरामः। इदानीं प्रातिपदिकमिति जातं। पुनः प्रातिपदिकस्य अर्थः प्रातिपदिकार्थः अत्र षष्ठी तत्पुरुषः। अत्र प्रातिपदिकार्थः इत्यत्र षष्ठी तत्पुरुषः अर्थः कः अत्रैव वर्ण्यते। यतोहि पुनः आवश्यकता आगच्छति अग्रे गत्वा। प्रातिपदिकस्य अर्थः अत्र प्रातिपदिक इति प्रकृतिः ङस् इति प्रत्ययः अग्रे अर्थ इति प्रातिपदिकम्। अत्र त्रीणि पदानि राजन्ते। अत्र षष्ठी तत्पुरुषः षष्ठी इति सूत्रेण भवतां ज्ञानमस्ति। इदानीम् अत्र अर्थ शब्दस्य बहुधा व्युत्पत्तिः अस्माभिः शास्त्रेषु दृश्यते। एका व्युत्पत्तिः नैयायिकैः प्रदर्शिता पदार्थ पद निरूपणावसरे पदस्य अर्थः पदार्थः किन्नाम पदार्थत्वम् इति विषये तत्र प्रतिपादितम्। तथैव अत्रापि प्रतिपादनं कार्यं किन्तु सभापति सर्वोपाध्यायेन काचित् अन्यापि व्युत्पत्तिः प्रदर्शिता। तां व्युत्पत्तिं प्रदर्श्य पुनः नैयायिक सम्मतां प्रसिद्धां व्युत्पत्तिं प्रदर्शयामः। किं भवति इदानीं तत्र व्युत्पत्तिः तैः कथं कृता। प्रातिपदिकस्य अर्थः प्रातिपदिकार्थः अर्थ धातु चुरादिगणे पठ्यते। अर्थ उपयाच्यायाम इति धातुः तत्र चुरादिगणे पठितः। अयम् आत्मनेपदी धातुः यथा अर्थयते प्रार्थयते इति रूपं भवति। प्रार्थयति इति रूपमपि भवति किन्तु केन प्रकारेण भवति नाम धातु प्रकरणे तत्र तस्य प्रयोग विषये विचारः अस्ति। अत्र अर्थ धातु अस्ति।
अर्थधातु याचनार्थकः। यद्यपि अर्थधातु याचनार्थकः किंतु धातूनाम् अनेकार्थत्वात् इति सिद्धान्तेन याचनार्थकोऽपि अर्थधातुः अस्माभिः ज्ञानार्थकः अंगीक्रियते। प्रातिपदिकार्थः, पदार्थः, धात्वर्थः ईदृशेषु स्थलेषु। अतः अर्थधातु इदानीं ज्ञानार्थकः। अर्थ्यते बुध्यते यः सः अर्थः इति व्युत्पत्त्या अकर्तरी चकारके संज्ञायाम् अर्थधातोः कर्मणि घञ् प्रत्ययः एवञ्च अर्थ घञ् इति जातम्। तत्र प्रकृतिभूतः यः अर्थधातुः तस्य अर्थधातोः ज्ञानमर्थः बोधः अर्थः। घञ् प्रत्ययः कर्मणि जातः तर्हि कर्म प्रत्ययस्य ज्ञानार्थक धातु योगे विषयतावान् अर्थः विषयः अर्थः। एकः विषयः प्रसंगाद् उच्यते भवतां कृते। यदा ज्ञानार्थकः धातुः, इच्छार्थकः धातुः अथवा यत्नार्थकः धातुः, इमे धातवः यदा भवन्ति तदा एभ्यः धातुभ्यः आगतानां कर्म प्रत्ययानां विषयः अर्थः भवति। यथा ज्ञातः अत्र तप्रत्ययः कर्मणि, अतः ज्ञान विषयः, इष्टः इच्छा विषयः, कृतः कृति विषयः एवं रूपेण अर्थः जायते। अतः प्रकृते भी अर्थ शब्दः कर्म साधन। कर्म साधन अर्थात कर्मणि यत्र घञ् प्रत्ययः एवञ्च अर्थः इत्यस्य बोध विषयः इत्यर्थः। प्रातिपदिकस्य इत्यत्र षष्ठी, षष्ठ्याः जन्यत्वम् अर्थः, जन्यता अर्थः एवञ्च प्रातिपदिकं जन्यता बोध विषयः इमे त्रयः भवन्ति। तत्र प्रातिपदिकस्य जः अर्थः प्रातिपदिकम्, यतोहि प्रातिपदिक शब्देन प्रातिपदिकम् अवबुध्यते अर्थात रामादि शब्दाः। तत्र प्रातिपदिक पदार्थस्य षष्ठ्यर्थे जन्यतायां निरूपितत्व संबंधेन अन्वयो भवति। एवञ्च प्रातिपदिक निरूपिता जा जन्यता, जन्यतायाः स्वरूप संबंधेन अर्थ पदार्थे पदार्थैक देशे बोधे स्वरूप संबंधेन अन्वय। एवञ्च प्रातिपदिक निरूपित जन्यता विशिष्टः यः बोधः तद विषयः अर्थः प्रातिपदिकार्थः। सामान्य भाषायाम् उच्यते चेत् अर्थात प्रातिपदिक जन्यः जः बोधः तादृश बोध विषयः अर्थः प्रातिपदिकार्थः। अर्थात प्रातिपदिक ज्ञानानन्तरं प्रातिपदिक श्रवणानन्तरं यस्य अर्थस्य बोधः भवति तयेव अर्थः प्रातिपदिकार्थः। यथा घट इति प्रातिपदिकं भवता उच्चार्यते, अस्माभिः घट प्रातिपदिकं श्रूयते। घट प्रातिपदिक श्रवणानन्तरं घटः इति अर्थः ज्ञायते। तत्र घटत्वम् अवबुध्यते, जातिरपि पुंस्त्वमपि अवबुध्यते, एकत्वमपि ज्ञायते, कर्तुः कारकस्यापि गानं भवति, स्वरूपमपि भासते। अतः सोढा प्रातिपदिक जन्य बोध विषया अर्थाः भवन्ति। इमे षट् अर्थाः प्रातिपदिकार्थाः। एवमेव घटमिति यदा उच्चार्यते तदा अमपद संविभ्यारित घटपद श्रवणानन्तरम् एवं बुद्धिर्भवति किमपि घट द्रव्यमस्ति, तत्र घटत्वं जातिरस्ति, तत्र पुंस्त्वमपि प्रतीयते, एकत्वमपि प्रतीयते, कर्म कारकं प्रतीयते, शब्दस्वरूपमपि प्रतीयते। शब्दस्वरूपं सर्वेषां मते प्रतीयते न वा इत्यत्र विवादः। नैयायिकाः नाङ्गीकुर्वन्ति। शब्देन शब्दस्य प्रतीतिर् न भवति, शब्देन शब्दस्य प्रतीति तु लक्षणया न तु शक्त्या। वैयाकरणाः शब्देन शब्दस्यापि प्रतीतिः शक्त्या एव जायते, अतएव सोढा प्रातिपदिका। तत्र बहूनि मतानि भूषणे अन्यत्र स्वरूपाणाम् एक शेष एक विभक्तो इत्यादिषु भाष्येऽपि आगतानि। एकं द्विकं त्रिकं चतुष्कं पंचकं सोढा अस्माभिः एकस्मिन् प्रबन्धे
न केवलं सोढ़ा प्रातिपदिकार्थः तदतिरिक्तोऽपि प्रातिपदिकार्थः ग्राह्यः अन्यथा परिमाण मात्रे प्रथमा इत्यस्य यदुदाहरणं नागोजी भट्टेन प्रदत्तं द्रोण इति तदुदाहरणं न संगच्छते यतो हि स्वयमेव सब्रवीति द्रोणः द्रोणत्वम् अथ च पुंस्त्वं परिमाणत्वं परिमाणम् अथ च संख्या बहवः अर्थाः तत्र प्रतीयन्ते अतः पंचैव प्रातिपदिकार्थः इति न सोढ़ा एव प्रातिपदिकार्थः इति न तदतिरिक्तोऽपि प्रातिपदिकार्थः अस्ति एवमेव तत्र संबोधने च सूत्र निरूपणावसरे एतत् सर्वं वदामः पंचकं प्रातिपदिकार्थः सोढ़ा प्रातिपदिकार्थः तदतिरिक्तोऽपि पदार्थः प्रातिपदिकार्थः ग्राह्यः न वा मम भाति सोढ़ा एव न सन्ति अन्येपि सन्ति ते प्रातिपदिकार्थाः अवश्यं ग्राह्याः भवन्ति तत्रैव विचारयामः संबोधने इति सूत्रस्य व्याख्यावसरे एवञ्च प्रातिपदिकजन्य बोध विषय अर्थः प्रातिपदिकार्थः इति प्रातिपदिकार्थ शब्द व्युत्पत्त्या लभ्यते न्याय दर्शनानुसारेण प्रसिद्धः यः पन्थः तं पन्थानम् अनुसरामः तदापि क्षतिर्नास्ति अर्थ शब्द अभिधेयपरः अभिधेयः अभिधा विषयः यथा पदार्थ शब्दस्य निरूपणं क्रियते अर्थः अभिधेयः अभिधेयः नाम अभिधा विषयः शक्यः शक्ति विषयः वाच्यः एवञ्च अर्थ शब्दस्य अभिधा विषयः इत्यर्थः प्रातिपदिकस्य इत्यत्र षष्ठ्याः वृत्तित्वमर्थः एवञ्च तस्यां षष्ठ्यर्थ वृत्तितायां प्रातिपदिकस्य निरूपितत्व संबंधेन अन्वयः षष्ठ्यर्थस्य वृत्तित्वस्य च स्वरूप संबंधेन तत्र अभिधायाम् अन्वयः एवञ्च प्रातिपदिक निष्ठाया अभिधा तद विषयः अर्थः प्रातिपदिकार्थः अथवा प्रातिपदिक निष्ठाया शक्ति तादृश शक्ति विषयः अर्थः प्रातिपदिकार्थः अर्थात घट प्रातिपदिके पट प्रातिपदिके वा या शक्ति वर्तते तस्याः शक्तेः यः यः विषयः अर्थः जेषु जेषु अर्थेषु घट प्रातिपदिकस्य शक्तिः गृहीता ते सर्वेपि अर्थाः घट प्रातिपदिकस्य प्रातिपदिकार्थः तत्र प्रातिपदिक निष्ठ शक्ति विषयी भूता अर्थाः के इति कारिका भवतां पुरतः अत्यन्तं प्रसिद्ध्यति स्वार्थो द्रव्यञ्च लिङ्गञ्च संख्याकारकमेव च अमी पंचैव नामार्था त्रयः केषाञ्चिदग्रिमाः एवं रूपेण कारिका अग्रे उच्यते इदानीमपि प्रसंगात् अस्माभिः उच्यते एवञ्च प्रातिपदिकस्य अर्थः प्रातिपदिकार्थः इति षष्ठी तत्पुरुषः प्रातिपदिकार्थ इत्यस्य प्रातिपदिक निष्ठ शक्ति विषयी भूतो अर्थः प्रातिपदिकार्थः अथवा प्रातिपदिक जन्य बोध विषयी भूतो अर्थः प्रातिपदिकार्थः एवं रूपेण प्रातिपदिकार्थ शब्दस्य निष्पत्ति अर्थ वर्णनम भवता कर्तुं शक्यते एवञ्च एतावत् पर्यन्तं वयम् आगताः तत्र पदं पदं प्रति प्रतिपदम् इति अव्ययीभावः प्रतिपदम् अर्हति प्रातिपदिकम् इति तद्धितान्तः ठञ् प्रत्ययः पुनश्च अत्र अग्रे प्रातिपदिकस्य अर्थः प्रातिपदिकार्थः इति तु तत्पुरुषः प्रातिपदिकस्य अर्थः प्रातिपदिकार्थः अग्रे पुनः प्रातिपदिकार्थस्य लिंगञ्च परिमाणञ्च वचनञ्चेति प्रातिपदिकार्थ लिंग परिमाण वचनानि प्रातिपदिकार्थ लिंग परिमाण वचनानि अयं द्वंद्व समासः अर्थात अत्र इतरेतर योग द्वंद्वः अतएव बहुवचनम् परवल लिंगम द्वंद्व तत्पुरुषयो इति नियमेन तत्र नपुंसकत्वम् यतो हि अन्ते वचन शब्दः वर्तते तस्य लिंगम नपुंसकत्वम् इति कृत्वा तत्र प्रातिपदिकार्थ लिंग परिमाण वचनानि अत्र द्वंद्व समासः पुनश्च प्रातिपदिकार्थ लिंग परिमाण वचनानि एव इति प्रातिपदिकार्थ लिंग परिमाण वचन मात्रं तस्मिन् प्रातिपदिकार्थ लिंग परिमाण वचन मात्रे अत्र समासः वक्तव्यः अत्र किं भवति भवद्भिः ज्ञायते एव प्रायेण समासे विभाषा अधिकारः वर्तते अतः समास वृत्तिः
प्रायेण विकल्पेन जायते, किंतु यत्र क्वचित यत्न विशेषः अथवा संदर्भ विशेषः तत्र तु नित्य समासः जायते। एवंच सर्वादौ समासः द्वेधा विभक्तुं शक्यते। समासः द्वेधा, कः? नित्यः अनित्यस्य। अनित्य समासः स भवति येषां पदे येषां पदानां समासः क्रियते तैः पदैरेव यदि विग्रहवाक्यं प्रदर्शयितुं शक्यते, लौकिकं विग्रहवाक्यं प्रदर्श्यते, लोके अर्थबोधनाय प्रयुज्यते, तदा समासः अनित्य समासः। यथा राजपुरुषः, अत्र षष्ठी इति सूत्रेण समासः। राजपुरुषः इति समस्तं पदम् अर्थबोधनाय लोके प्रयुज्यते। तथैव पदद्वय घटितः यः राजपुरुषः इति समासः, तत्समास घटके द्वे पदे पृथक्कृत्य लोके अर्थबोधनाय प्रयुज्येते। यथा राज्ञः पुरुषः इति राजपुरुषः इत्यस्यापि लोके प्रयोगः। अस्य समस्तस्य राजपुरुषस्य इति पदस्य यद् लौकिकं विग्रहवाक्यं राज्ञः पुरुषः इति तस्यापि वाक्यस्य अर्थबोधाय लोके प्रयोगः भवति। अतः अयं समासः अनित्यः समासः। समासस्य नित्यत्वं कदा भवति? तदा एव नित्यत्वं स्थितिद्वयम्। यदा समस्तस्य पदस्य लौकिकं विग्रहवाक्यं वक्तुमेव न शक्यते, यस्य लौकिक विग्रह एव भवितुं नार्हति, तथा विधा समासः अस्माभिः किमुच्यते? नित्य समासः। स अविग्रह इति उच्यते। समासः अस्ति तर्हि विग्रहेण भाव्यमेव, विग्रह नास्ति इति वक्तुं न शक्यते, किन्तु यः विग्रह आवश्यकः तावन् मात्रम् इष्यते। समासस्य कृते लौकिकं विग्रहवाक्यं नावश्यकं, तद्वाक्यं केवलम् अर्थप्रदर्शनाय समासस्य प्रवृत्तिस्तु अलौकिके विग्रहवाक्येव जायते। अतः अत्र अलौकिक विग्रहवाक्यं तु सर्वेषामेव भवति, अलौकिकं विग्रहवाक्यं नास्ति इति वक्तुं न शक्यते। अतः यथा कृष्णसर्पः, कृष्णसर्प इति नाम सर्प विशेषस्य, अत्र लौकिकं विग्रहवाक्यं वक्तुं न शक्यते अर्थभेदात्। कृष्णसर्पः जाति विशेष सर्पः, अस्य यदि विग्रहम् उच्यते, विग्रहवाक्यम् उच्यते कृष्णश्चासौ सर्पः, तदा हिंदी भाषायां काला साप इति अवगम्यते। स अर्थः समस्तेन कृष्ण सर्प शब्देन नैव विवक्षितः। एतावता अस्य लौकिकं विग्रहवाक्यं नैव दीयते, केवलम् अलौकिकमेव विग्रहवाक्यं कृष्णसु सर्पसु। यथा कस्यचित् नाम अस्ति, अस्माकं नाम ब्रजभूषणः, शुद्धं रूपं भवति व्रजभूषणः। अस्य लौकिकं विग्रहवाक्यं वक्तुं न शक्यते। लौकिक विग्रहवाक्यम् उच्यते चेत् तदा कः अर्थः भवति? यः व्रजं भूषयति, व्रजस्य भूषणः यः भगवान् कृष्णः, किंतु समस्तेन पदेन अयं मांसपिंड विशेषः उच्यते। अतः समासस्य यः अर्थः तमर्थं प्रतिपादयितुं न क्षमम् इदं लौकिकं वाक्यं। यदि वृत्त्यर्थावबोधकं वाक्यं न भवति तदा तु विग्रह एव न भवति। अतः ईदृशे स्थले संज्ञा पदेषु तत्र लौकिक विग्रह वाक्यं न भवति। अतएव क्वचित् क्वचित् सिद्धांत कौमुद्याम् उच्यते वाक्येन संज्ञा अनवगमात् नित्य समासोऽयम् इति पंक्तिः तत्र तत्र अस्माभिः कौमुद्यां दृश्यते। अतः एकः नित्य समासः तथा भूतः यस्य लौकिक विग्रहो नास्ति, केवलम् अलौकिक विग्रह मात्रं, तथा भूतः अस्माभिः विग्रह वाक्यं दृश्यते। द्वितीयस्तावत् ययोः पदयोः समासः ताभ्यां पदाभ्यां विग्रह वाक्यं न भवति, अपितु अन्येन पदेन समासः, अन्येन पदेन तत्र विग्रहः। यथा अन्यो देशः देशान्तरं
अन्या भाषा भाषांतरम अत्र किं भवति विग्रहवाक्ये अन्य इति पदम आगतम समासे अंतर इति पदम आगतम अतः जेन अंतर पदेन समासः भवति तद अंतर पदम लौकिक विग्रह वाक्ये न प्रयुज्यते अतएव ईदृशः समासोपि अस्माभिः नित्य समासः उच्यते अतएव उच्यते नित्य समासः क्वचित् अस्वपद विग्रहः क्वचित् अविग्रहः अस्वपद विग्रह इत्यस्य नास्ति स्वपदेन समास घटकेन पदेन विग्रह सह अस्वपद विग्रह यत्र च किमस्ति समास घटकेनैव पदेन लौकिकः विग्रहः स तु अनित्यः यथा राजपुरुषः राज्ञः पुरुषः प्रकृते प्रातिपदिकार्थ लिंग परिमाण वचन मात्रे प्रथमा इति सूत्रे किमस्ति अत्र प्रातिपदिकार्थ लिंग परिमाण वचनानि एव पश्यतु एव पदेन साकं विग्रहः मात्र पदेन साकं समासः अतः समास घटकी भूतेन मात्र पदेन अत्र विग्रहो न दृश्यते इति कृत्वा अयं नित्य समासः अर्थात विग्रह एव पदेन समासस्तावत् मात्र पदेन अतः अत्र नित्य समासः किंतु नित्य समासः इति संज्ञा पाणिनिना तु न दत्ता नित्य समासः इति संज्ञा तु पाणिनिना नैव दत्ता क्वचित् एवमेव बहुनि बहव्यः संज्ञाः समासे भवन्ति तासां संज्ञानां निदर्शनं पाणिनिना नैव कृतं व्यवहारिकी सा संज्ञा यथा साक्षात् उपपद समासः इति संज्ञा नास्ति कर्मधारय इति संज्ञा अस्ति दिगु इति संज्ञा अस्ति नित्य समासः इति संज्ञा नास्ति योगार्थोऽयम् अर्थात नित्यत्वे सति समासत्वं यत्र अवगम्यते स समासः नित्य समासः किंतु स समासः कः नाम वक्तव्यम् यथा केवल समासः अस्ति अथवा अव्ययी भावः तत्पुरुषः अथवा केन वचनेन अत्र समासः तदा उच्यते अयं तु तत्पुरुषः अत्र केन समासः मयूर वंशकादयश्च इति सूत्रेण अत्र समासः भवति मयूर वंशकादयश्च अनेन सूत्रेण निपातनं क्रियते यत्र तत्पुरुषः समासः अस्ति समास विधायकं किंचित् वचनं नास्ति तत्र अनेन सूत्रेण समासः भवति एतद् वचनानुरोधेन बहूनि वचनानि अपि तत्र तत्र कल्प्यन्ते यथा परंपरायां मात्रांतरयोः नित्य समासः क्लिवत्वञ्च इति वचनम् अर्थात मात्र शब्दस्य अंतर शब्दस्य च सुबन्तेन साकं नित्य समासः नपुंसकत्वञ्च भवति इति वचनमस्ति किंतु वचनं पश्यन्तु क्वापि गणे अस्माभिः इदं वचनं नावलोकितं किंतु काशीस्थ परंपरायाम् अन्यत्र परंपरायां प्रसिद्धम् इदं वचनं कुतः इदं निपातनं यद्यद् आवश्यकं तत्तत् परिकल्प्यतां तत्तत् वचनम् उच्यताम् अतएव इदं वचनं परिकल्प्य समासः प्रदर्श्यते यद्यपि वचनमिदं तत्र क्वापि नास्ति किमस्ति परंपरायां बहुधा अस्माभिः तादृशापि प्रयोगाः भवन्ति ये प्रयोगाः व्याकरण दृष्ट्या सम्यक् न सन्ति तथापि अस्माभिः तथा उच्यते संस्कारवशात् तत्र बहुधा अस्माभिः दृष्टम् अद्यैव प्रातः काले क्वचित् अस्माभिः दृष्टं वा अस्माभिः सर्वदा उच्यते यथा इप्सित शब्दे आप धातु सन प्रत्यय आप इति दित्वम् पूर्वं मयापि एवमेव स्मरणं कृतम् आसीत् किंतु अत्र अयं धातुः अजादिः अतः आप इति दित्वं कथं भवति किंतु उच्यते परंपरायां सर्वैः आप इति दित्वं बहवः एवं विषयाः सन्ति अतः यथा अस्माभिः परिष्कारः पठ्यते तथा अस्माभिः प्रक्रिया अपि दर्शनीया सापि प्रक्रिया कथम अस्ति केन प्रकारेण भवति सर्वदा तत्र प्रयासः कार्यः नो चेत् एकमपि सूत्रम् आजीवनं पठ्यते तत् सूत्रं पारं गन्तुं तस्य सूत्रस्य पारं गन्तुं न वयं शक्नुमः मया इदमेव अनुभूतं कारक प्रकरणस्य बहूनि सूत्राणि प्रायेण सर्वाणि सूत्राणि बहुधा पठितानि बहुधा अध्यापितानि किंतु तथापि पदे पदे संशयः पुनरपि जायते अतएव कदाचित् भाष्यं पश्यामि कौमुदीं पश्यामि मनोरमां पश्यामि
बहवः विषयाः सन्ति यत्र संशयाः भवन्ति भवद्भिरपि अत्र प्रातिपदिकार सूत्रम संबोधने च क्वचित क्वचित केचन वदन्ति भो किमर्थं बहुधा पठ्यते पाठ्यते तथा नास्ति। प्रक्रियासु प्रायेण संदेह निवृत्तिर्जायते किंतु आर्थिकेषु प्रकरणेषु संदेहाः तत्र पदे पदे जायन्ते, नूतना संदेहाः आगच्छन्ति गच्छन्ति च। तैः संदेहैः ताभिः शङ्काभिः साकं लीला अस्माभिः भवता च क्रियते करणीया अपि, या सा लीला तु विदुषां कृते मोदाय भवति। अतः इदानीं मयूरवंशकादयश्चेति सूत्रेण अत्र समासः भवति। सोऽपि समासः तत्पुरुषः इति समासः वक्तुं शक्यते। एवमेव क्वचिदागच्छति प्रायेण एकत्र अयं विषयः आगच्छति यथा परिभाषेन्दुशेखरः, परिभाषेन्दुशेखरः, तत्र परिभाषेन्दुः परिभाषा इंदुरिव अथवा परिभाषा एव इंदुः। यदा इंदुरिव उच्यते तदा उपमितं तु अस्ति समासस्य कृते, उपमेयस्य समासः भवितुमर्हति, किन्तु उपमानस्य समासः कथं भवेत्? परिभाषा इव इंदुः। तदापि अयमेव पन्थाः मयूरवंशकादयश्च इति सूत्रेण बहुधा समासः एवं भूतः अस्माभिः अवलोक्यते। यत्र अस्य आवश्यकता भवति तत्र समय क्या हो रहा? इदानीं समयः प्रायेण भवति। किम् आसीत् अद्य? प्रतिपत् तिथिरासीत्। अस्माकं सर्वं महोदय उक्तं पंक्ति अद्य न पठनीया, यतोहि अद्य प्रतिपदः तिथि इति कृत्वा अस्माभिः पंक्तिं विहाय व्याख्यानं दत्तम्। इतः अग्रे अस्माभिः स्वः भवतां पुरतः उच्यते। भवतां संदेहः अस्ति चेत् भवद्भिः लिखित्वा ते संदेहाः प्रेषणीयाः।